नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। परम पूज्यानां विश्वनाथ स्वरूपाणां अस्मद्विद्या गुरूणां चरणारविन्दयोः साष्टांगं प्रणिपत्य पूज्यानां अध्यापनैकव्रतानां अशेष लोकहितंकराणां स्वामी चरणानां पादपद्मयोश्च सश्रद्धं प्रणम्य अद्यतनं व्याख्यानं प्रारभ्यते। पूर्व पक्षिभिः प्रत्ययान्त तदादि पर्युदासा भावे त्रयः हेतवः प्रदर्शिताः आसन्। तेषु द्वयोः हेतोः निरासः ह्यस्तने व्याख्याने जातः आसीत्। केवलम् एकः हेतुः आसीत्। येन हेतुना प्रत्ययान्त तदादि पर्युदासे क्रियमाणेपि समास ग्रहणस्य नियमार्थत्वं न संभवति, यतोहि चणक समुदायो चणको न इत्यस्य वाक्यस्य प्रामाण्यापत्तिवारणाय व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताकः भेदः नांगीक्रियते। एवंच प्रत्ययान्त तदादि समुदाये प्रत्ययान्त तदादित्वावच्छिन्न प्रतियोगिताक भेदस्य अनंगीकारात् राजन्यस् पुरुषो इति प्रत्ययान्त तदादि समुदायः प्रत्ययान्त तदादि भिन्नः न वर्तते इति कृत्वा अर्थवत् सूत्रेण प्रातिपदिक संज्ञायाः प्राप्तिः नास्ति। अतः समासस्य नियमार्थत्व संपादनाय अपि प्रत्ययान्त तदादि पर्युदासः न कर्तव्यः इति पूर्व पक्षिणा उक्तमासीत्। अधुना तस्य समाधानम् अधुना सिद्धान्तिभिः किं वक्तव्यं यत् प्रत्ययान्त तदादि समुदायेपि प्रत्ययान्तो न अर्थात प्रत्ययान्त तदादि समुदायः प्रत्ययान्त भिन्नः इति भेदः वक्तव्यः। अथ च चणक समुदायो चणको न इति वाक्यस्य
प्रामाण्यापत्तिश्च वारणीया इति सिद्धान्तिभिः द्वयं साधनीयं वर्तते। तर्हि सिद्धान्ती वदति यत् यह व्यासज्य वृत्ति धर्मावच्छिन्न अनियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदम नांगीकरोति तन्मतेपि समुदाय भेदः अवयवे स्वीक्रियते। यथा घट समुदाय भेदः घटे वर्तते, घटः न घट समुदायः इति प्रतीतिः भवति। घट समुदायः इत्युक्ते द्वौ घटौ त्रयः घटाः वा, तर्हि यत्र एकः घटः अस्ति तत्र द्वौ घटौ न स्तः, त्रयः घटाः न सन्ति इति लोके प्रतीतिः भवति। अस्माभिः व्यवहारेऽपि प्रयुज्यते। कस्यचित् पुंसः पार्श्वे एकः घटः अस्ति तर्हि तस्य पुंसः पार्श्वे द्वौ घटौ न स्तः, त्रयः घटाः न सन्ति, चत्वारः घटाः न सन्ति इति बहुधा लोकव्यवहारेऽपि प्रयुज्यते। एवञ्च एकस्मिन् घटे द्वयोः घटयोः भेदः वक्तुं शक्यते। घटः एकत्व विशिष्टः घटः द्वित्व विशिष्टौ घटौ न इति भेदः प्रामाणिकः, यतोहि लोके तथा प्रतीतिः भवति। एवञ्च घटः घट समुदाय भिन्नः इति प्रतीति साक्षिकः घट समुदायत्वावच्छिन्न प्रतियोगिताकः घटानियोगिताकः भेदः अंगीक्रियते तैरपि। तर्हि वैयाकरणैः उच्यते यथा समुदाय भेदः अवयवे भवद्भिः अंगीक्रियते तद्वत् समास ग्रहणस्य नियमार्थ प्रतिपादन परक भाष्य प्रामाण्यात् अवयव भेदः अपि समुदाये अस्माभिः अंगीकरिष्यते। तर्हि यथा अवयवः समुदायात् भिन्नः तद्वत् अवयवादपि समुदायः भिन्नः। एवञ्च यथा अवयवे एकस्मिन् घटे घट समुदाय भेदः वर्तते तद्वत् एकस्य घटस्य भेदः अपि घट समुदाये अस्ति। तथा च प्रकृतस्थले प्रत्ययान्त तदादि समुदाय भेदः पूर्वपक्षिणान्वये एकस्मिन् प्रत्ययान्त तदादौ वर्तते, स स्वीकरोति। तर्हि सिद्धान्तिभिः उच्यते एकस्य प्रत्ययान्त तदादेः भेदः अपि प्रत्ययान्त तदादि समुदाये अस्माभिः स्वीकरिष्यते। एवञ्च प्रत्ययान्त तदादिः प्रत्ययान्त तदादि न इति प्रतीति साक्षिकः भेदः प्रत्ययान्त तदादि समुदाये प्रत्ययान्त तदादि प्रतियोगिक भेदः वक्तुं शक्यते। अतः राजन्नस् पुरुषसु अयं प्रत्ययान्त तदादि समुदायः प्रत्ययान्त तदादि भिन्नः अस्ति इति कृत्वा तस्य पूर्वसूत्रेण प्रातिपदिक संज्ञायाः प्राप्ति वर्तते। तदुपरि पूर्वपक्षी वदति यत् तथा स्वीकारे भवतान्नये चणक समुदायो चणको न इति वाक्यस्य प्रामाण्यापत्तिः
दुर्धरा स्यात् यतोहि अवयव भेदः भवद्भिः समुदाये अंगीकृतः। अस्मन्मते किमस्ति, समुदाय भेदः अवयवे अस्ति किन्तु अवयव भेदः समुदाये न वर्तते। अतः प्रत्येकं चणकः चणक समुदायात् भिन्नः भवन् अपि प्रत्येकं चणकात् चणक समुदायः न भिद्यते। अतः अस्माकं नये यदा चणक समुदायम् उद्दिश्य प्रत्येकं चणक भेदः विधीयते तदा तस्य वाक्यस्य प्रामाण्यं न भवति, यतोहि समुदाये अवयव भेदः अस्माभिः अंगीकर्तुं नांगीक्रियते। भवद्भिस्तु यथा समुदाय भेदः अवयवे अस्ति तदवत् अवयव भेदः समुदाये अस्ति इति भवद्भिः अंगीकृतम्। तथा च चणक समुदायेपि प्रत्येकं चणक भेदः स्यात्। तथा च चणक समुदायो चणको न इति वाक्यस्य प्रामाण्यापत्तिः स्यात्। तदुपरि सिद्धांती वदति अस्तु इदानीं भवतामेव मतम् अहं स्वीकरोमि यत् अवयव भेदः समुदाये न भवति। सत्यं, तेन कश्चन नियमः भवद्भिः उन्नीतः यत् व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः न स्वीक्रियते इति नियमः उन्नीतः। तर्हि अयं नियमः कुत्र प्रवर्तते कुत्र च न प्रवर्तते इति किंचित् विभावनीयम्। तर्हि अयं नियमः भेद विधेय स्थले प्रवर्तते, यत्र भेदस्य विधेयता न भवति तादृश स्थले अयं नियमः न प्रवर्तते। यत्र सावधानतया श्रोतव्यम्। व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः नांगीक्रियते। अमुं नियमं सिद्धांती अपि स्वीकरोति। तथा च अधुना सिद्धांती नान्यये चणक समुदायो चणको न इति वाक्यस्य प्रामाण्यापत्तिः नास्ति, किन्तु अभिष्टं न सिद्ध्यति। प्रत्ययान्त तदादि समुदाये प्रत्ययान्त तदादि प्रतियोगिक भेदः इदानीं पर्यन्तं वक्तुं न शक्यते। तदर्थं सिद्धांती वदति यत् व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः कुत्र नांगीक्रियते इति किंचित् विभावनीयम्। तर्हि पूर्व पक्षी पृच्छति कुत्र नांगीक्रियते। तर्हि सिद्धांती वदति यत् अयं भेदः एतादृशः भेदः इत्युक्ते व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः नांगीक्रियते इति नियमः कुतः उन्नीतः। यतोहि वाक्ये लोके चणक समुदायो चणको न इति प्रतीतिः न भवति। यतः इयं प्रतीतिः न भवति तस्मादेव अयं पूर्वोक्तः नियमः भवद्भिः स्वीकृतः। किन्तु यथा चणक समुदायो चणको न इति प्रतीतिः लोके न भवति तद्वत् अन्यापि एका प्रतीतिः वर्तते या प्रतीतिः लोके भवति। का प्रतीतिः? अबालकं मनुष्यम् आनय। अयं प्रयोगः लोके भवति।
अबालकं मनुष्यम् आनय। अयं प्रयोगः लोके भवति। अथवा अमनुष्यम् अमनुष्यम् पशु समुदायम् आनय। अयं प्रयोगः साधु वर्तते। तस्य कः अर्थः? मनुष्य भिन्नं पशु समुदायम् आनय। इयं प्रतीतिः भवति। एतादृश्यः बहवः प्रतीतयः वर्तन्ते, याः प्रतीतयः लोके भवन्ति। तदनुरोधात् व्यासज्य वृत्ति धर्मावच्छिन्नानियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदे भेदः नांगीक्रियते इत्यस्मिन् नियमे संकोचः अस्माभिः क्रियते। कीदृशः संकोचः? तर्हि यत्र भेदः विधेयो भवति तादृशस्थले अयं नियमः प्रवर्तते। अयं नियमः इत्युक्ते व्यासज्य वृत्ति धर्मावच्छिन्नानियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्नानियोगिताक भेदः नांगीक्रियते। अयं नियमः भेद विधेय स्थले प्रवर्तते। यत्र भेद विधेयः भेदः विधेयः न वर्तते तादृश स्थले अयं नियमः न प्रवर्तते। अत्र पश्यन्तु, चणक समुदायो चणको न इति वाक्येन यदा अधः वाक्यं स्यात् तदा किम् उद्दिश्य कस्य विधानं स्यात्? तर्हि चणक समुदायम् उद्दिश्य चणक भेदस्य विधानं स्यात्। तर्हि अत्र विधेयता कस्य अस्ति? चणक भेदस्य। अतः चणक समुदायो चणको न इदं स्थलं भेद विधेयक स्थलं वर्तते। अतः एतादृश स्थले व्यासज्य वृत्ति धर्मावच्छिन्नानियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः नांगीकरिष्यते। प्रकृत स्थले अमनुष्यं पशु समुदायम् आनय। अत्रापि अस्य वाक्यस्य कः अर्थः भवति? मनुष्य भिन्नं पशु समुदायम् आनय। तर्हि अत्र मनुष्य भिन्नम् इत्युक्ते मनुष्य प्रतियोगिक भेदवन्तं पशु समुदायम् आनय। तर्हि मनुष्य प्रतियोगिक भेदः पशु समुदाये अत्र उच्यते। तर्हि भेदस्य अनियोगी भवति पशु समुदायः, अनियोगितावच्छेदको धर्मः पशु समुदायत्व रूपो धर्मः, स च धर्मः व्यासज्य वृत्ति धर्मः। एवंच व्यासज्य वृत्ति धर्मावच्छिन्नानियोगिताक मनुष्य प्रतियोगिताक अयं भेदः भवति। यदा कंचन एकम् अपि मनुष्यं भेद प्रतियोगितया विवक्षामः तदानीमपि अमनुष्यं पशु समुदायम् आनय इति वाक्यम् इष्यते एव। तर्हि
अयं भेदः पशु समुदाये बोध्यमानः भेदः अपि व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः भवति। किंतु अत्र तु भवदुक्तः नियमः न प्रवर्तते। अतएव इदम् एतादृशं वाक्यं लोके प्रयुज्यते। कथं न प्रवर्तते? यतोहि अत्र वस्तुतः भेदस्य विधेयता न वर्तते, अपितु आनयनस्य विधेयता वर्तते। अमनुष्यं पशु समुदायम् आनय, अमनुष्यं पशु समुदायम् उद्दिश्य आनयनं विधीयते। अतः इदं भेद विधेयक स्थलं न भवति इति कृत्वा अत्र व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः नांगीक्रियते। कृपया अधुना कस्यचित् म्यूट कर्तव्यम् अस्ति इति प्रतिभाति। तर्हि कृत्तद्धित अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेणापि भेदः न विधीयते, अपितु प्रातिपदिक संज्ञा विधीयते। यतोहि प्रत्ययान्त तदादि भिन्नम् अर्थवत् शब्द स्वरूपं प्रातिपदिकं भवति। तर्हि इदानीं प्रत्ययान्त तदादि भिन्नम् अर्थवत् शब्द स्वरूपम् उद्दिश्य प्रातिपदिक संज्ञा विधीयते। तर्हि इदं स्थलं भेद विधेयक स्थलं वर्तते अथवा तदतिरिक्तम् अस्ति? तदतिरिक्तम् अस्ति महोदय। साधु। अतः यथा अमनुष्यं पशु समुदायम् आनय इत्यत्र आनयनस्य विधेयतया तादृश स्थले व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः अंगीक्रियते। यतोहि अयं नियमः भेद विधेय स्थले एव प्रवर्तते, आनयनं तु न भेदः। अतः आनयनस्य अत्र विधेयत्वात् एतादृश स्थले व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः अंगीक्रियते। अतएव मनुष्य भिन्नं पशु समुदायम् आनय इति वाक्यस्य लोके प्रामाण्यं भवति। तद्वदेव अत्र प्रकृतस्थले प्रत्ययान्त तदादि भिन्नं प्रत्ययान्त तदादि समुदायः प्रातिपदिकं भवति इति वाक्य योजना स्यात्। केवलं प्रत्ययान्त तदादि भिन्नः प्रत्ययान्त तदादि समुदायः इति तु न। अधुना प्रत्ययान्त तदादि भिन्नः प्रत्ययान्त तदादि समुदायः तेन अर्थवत् सूत्रस्य किं प्रयोजनं सिद्ध्यति? तर्हि किं वक्तव्यं? प्रत्ययान्त तदादि भिन्नं प्रत्ययान्त तदादि समुदायः अर्थवत् शब्द स्वरूपं प्रातिपदिकं भवति। तर्हि अत्र प्रातिपदिकम् इति विधेयं वर्तते। प्रत्ययान्त तदादि भिन्नम् अर्थवत् शब्द स्वरूपम् उद्देश्यं वर्तते। अर्थवत् शब्द स्वरूप शब्देन राजन् ङस् पुरुषु अयं प्रत्ययान्त तदादि समुदायः विवक्षितः वर्तते। तर्हि प्रत्ययान्त तदादि भिन्नम् अर्थवत् शब्द स्वरूपं प्रातिपदिकं भवति। अस्मिन् वाक्ये प्रातिपदिक संज्ञायाः एव विधेयता वर्तते, भेदस्य विधेयता नास्ति इति कृत्वा अत्र व्यासज्य वृत्ति धर्मावच्छिन्ना नियोगिताक
प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः नांगीक्रियते अस्य नियमस्य प्रवृत्तिः न भविष्यति तथा च अत्र प्रत्ययान्त तदादि समुदायम् उद्दिश्य प्रत्ययान्त तदादि प्रतियोगिक भेदः अंगीकर्तुं शक्यते अतः समास ग्रह प्रत्ययान्त तदादि पर्युदास पक्षेपि समास ग्रहणस्य नियमार्थत्वमेव भवति न तु विध्यर्थत्वम् इति त्रयाणामपि हेतूनां निरासः जातः। एतावत् पर्यन्तम् अस्माभिः किं विचारितं यत् प्रत्ययान्त तदादि पर्युदासा भावे ये दोषाः आगताः आसन् ते सर्वेपि दोषाः अव्याप्तिरूपाः। यतो हि किंचित क्रमेण सारतया वदामि। प्रत्ययान्त तदादि पर्युदासा भावे परमगार्ग्यायण इत्यस्य प्रातिपदिक संज्ञा न स्यात् तर्हि तत्र प्रातिपदिक संज्ञा इष्टा आसीत्। प्रातिपदिक संज्ञायाः परमगार्ग्यायण इति लक्ष्यम् आसीत् तत्र लक्षणं न गच्छति स्म इति कृत्वा अव्याप्तिः। पुनः बहुपटु जस् इत्यस्य प्रातिपदिक संज्ञा न स्यात् तर्हि तत्रापि प्रातिपदिक संज्ञा इष्टा आसीत्। प्रातिपदिक संज्ञायाः बहुपटु जस् इति लक्ष्यम् आसीत् तत्र लक्षणं न गच्छति स्म इति कृत्वा अव्याप्तिः। एवञ्च बहुपटु सु इत्यस्य आमन्त्रित प्रातिपदिक संज्ञायाः अभावे इत्युक्ते बहुपटु शब्दात् सुविभक्तेः विहितत्वाभावे तस्य आमन्त्रित संज्ञा न स्यात्। तत्र आमन्त्रित संज्ञा इष्टा आसीत् आमन्त्रित संज्ञायाः लक्ष्यमासीत् अतः तत्र आमन्त्रित संज्ञा विधानार्थं बहुपटु सु इत्यस्य प्रातिपदिक संज्ञां विधाय पुनः बहुपटु शब्दात् सुविभक्तिः उत्पादनीयः येन आमन्त्रित संज्ञा स्यात्। तर्हि अत्रापि अव्याप्तिः। तर्हि एतावत् पर्यन्तं प्रत्ययान्त तदादि पर्युदासा भावे यत्र यत्र दोषः आपादितः स सर्वोऽपि दोषः अव्याप्ति रूपः दोषः। तन्निराकरणार्थं प्रत्ययान्त तदादि पर्युदासः अपेक्षते। इदानीम् अतिव्याप्ति रूपः दोषः उच्यते यत् प्रत्ययान्त तदादि पर्युदासा भावे केचन अतिव्याप्ति रूपाः दोषाः अपि वर्तन्ते। तेषां दोषाणां निरूपणं प्रौढमनोरमायां दीक्षितैः कृतं वर्तते। तत्र यद्यपि अव्याप्ति रूपाणां दोषाणाम् उद्भावनं लघुशब्देन्दुशेखरे प्रौढमनोरमायां तत्तत् टीका ग्रंथेषु वा नैव वर्तते। प्रौढमनोरमायां प्रत्ययान्त तदादि पर्युदासा भावे अत्र दोषः स्यात् इति ये दोषाः उक्ताः ते सर्वेपि दोषाः अतिव्याप्ति रूपाः। अतः इदानीं पर्यन्तम् अस्माभिः ये दोषाः अवगताः ते सर्वेपि दोषाः अव्याप्ति रूपाः। अधुना प्रत्ययान्त तदादि पर्युदासः न क्रियते चेत् हरिषु करोषि इत्यादौ विभक्ति विशिष्टस्य प्रातिपदिक संज्ञा स्यात्। अत्र प्रातिपदिक संज्ञा नेष्यते। हरिषु करोषि इति प्रातिपदिक संज्ञायाः लक्ष्यं न वर्तते। प्रत्ययान्त तदादि पर्युदासा भावे अत्रापि अलक्ष्ये लक्षणं गच्छेत् तथा च तस्य प्रातिपदिक संज्ञा स्यात्। कथम्? अधुना हरिषु करोषि इति पदं कथं सिद्ध्यति इति मन्येऽहं न निरूपणीयं वर्तते। भवन्तः विद्वांसः अतः जानन्त्येव।
अतः साक्षात् दोषः उच्यते। हरिषु करोषि इति पूर्वं हरिषु अयं प्रकृति प्रत्यय समुदायः धातु भिन्नः वर्तते, प्रत्यय भिन्नः अस्ति, अर्थवान् अपि वर्तते इति कृत्वा तस्य प्रातिपदिक संज्ञा स्यात्। एवमेव करोषि इत्यत्रापि धातु भेदस्य प्रत्यय भेदस्य अर्थवत् शब्द स्वरूपस्य च सत्वात् अत्रापि प्रातिपदिकत्वं स्यात्। तर्हि हरिषु इत्यत्र प्रातिपदिक संज्ञा हरिषु इत्यस्य प्रातिपदिक संज्ञा व्यावृत्त्यर्थमेव प्रत्ययान्त तदादि पर्युदासः कर्तव्यः इति सिद्धान्तिना उच्यते। यदा क्रियते चेत् तदा हरिषु अयं समुदायः प्रत्ययान्त तदादि एव वर्तते, प्रत्ययान्त तदादि भिन्नः नास्ति। अयं समुदायः इत्युक्ते प्रकृति प्रत्यय समुदायः। अत्र हरिषु इत्यत्र प्रकृतिः वर्तते, प्रत्ययश्च वर्तते, द्वौ स्तः। अतः तयोः प्रकृति प्रत्यययोः अयं समुदायः। तर्हि अत्र हरिषु अयं शब्दः प्रत्ययान्त तदादि एव वर्तते, प्रत्ययान्त तदादि भिन्नः नास्ति, अतः तस्य प्रातिपदिक संज्ञा न भवति। इदानीं भट्टोजिदीक्षितैः अतिव्याप्ति प्रदर्शनाय यः प्रयोगः हरिषु करोषि इति स्वीकृतः, अधुना तद आधारीकृत्यैव विचाराः क्रियन्ते। अधुना हरिषु इत्यस्य प्रातिपदिक संज्ञा स्यात्। पूर्वपक्षी पृच्छति हरिषु इत्यस्य यदि प्रातिपदिक संज्ञा स्यात् तर्हि दोषः कः? तर्हि सिद्धान्ती वदति यत् एकवचनम् उत्सर्गतः करिष्यते इति भाष्यवचन प्रामाण्यात् अत्र हरिषु इत्यस्मात् शब्दात् औत्सर्गिकम् एकवचनं स्यात्। अथ च हरिषु इत्यस्य प्रातिपदिक संज्ञा स्यात् तदा सुपोधातु प्रातिपदिकयोः इति सूत्रेण प्रातिपदिकावयवत्वात् हरिषु इत्यत्र विद्यमानस्य षु इत्यस्य सुपः लुक् च स्यात्। अतः तस्य लुक् मा भूत् एतदर्थं प्रत्ययान्त तदादि पर्युदासः कर्तव्यः इति द्वयं प्रयोजनम् उक्तम्। अधुना औत्सर्गिकम् एकवचनं न स्यात्, तदर्थं प्रत्ययान्त तदादि पर्युदासः कर्तव्यः। एवञ्च सुपोधातु प्रातिपदिकयोः इति सूत्रेण प्रातिपदिकावयवत्वात् सुपः लुक् न स्यात्, तदर्थं प्रत्ययान्त तदादि पर्युदासः कर्तव्यः इति सुबन्त स्थले इदं प्रयोजनद्वयम्। यद्यपि करोषि इत्यस्य प्रातिपदिक संज्ञायां ततः औत्सर्गिक एकवचनस्य आपत्तिः अस्ति, तथापि अन्यस्मिन् तिङन्त स्थले यदि प्रातिपदिक संज्ञा स्यात् तर्हि एकवचनोत्पत्त्यतिरिक्त रूपः अपि दोषः वर्तते। यथा पचेरन्, पचेरन् इति तिङन्त स्थलं। पचेरन् इत्यस्य यदि प्रातिपदिक संज्ञा स्यात् तथा च
नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नका प्रातिपदिकान्तस्य पचेरन् शब्दावयवस्य नकारस्य लोपः स्यात्। अतः पचेरन् इत्यत्र न लोपवारणाय, करोषि इत्यत्र सुप्रत्ययस्योत्पत्तिवारणाय प्रत्ययान्त तदादि पर्युदासः कर्तव्यः। एवमेव सर्वस्मिन् इत्यस्य यदि प्रातिपदिक संज्ञा स्यात् तर्हि नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारलोपापत्तिश्च स्यात्। तदर्थमपि प्रत्ययान्त तदादि पर्युदासः कर्तव्यः। तर्हि अधुना प्रत्ययान्त तदादि पर्युदासस्य प्रयोजनं वर्तते अतिव्याप्तेः निरासः। अतिव्याप्ति दोषे सति कः कः दोषः? तर्हि हरिषु इत्यत्र एतत् मनसि निधातव्यम्। हरिषु इत्यत्र एकवचनम् औत्सर्गिकं करिष्यते इति भाष्य प्रामाण्यात् औत्सर्गिक एकवचन प्रत्ययस्यापत्तिः। सर्वत्रापि प्रत्ययान्तस्य प्रातिपदिक संज्ञायाम् अयं दोषः सर्वत्रापि। द्वितीयः दोषः यत् हरिषु इत्यत्र सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुपः सुपः लुक्च स्यात्। पचेरन् इत्यत्र न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपापत्तिः। सर्वस्मिन् इत्यत्र च न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपापत्तिः स्यात्। इमानि दूषणानि वर्तन्ते। अतः प्रत्ययान्त तदादि पर्युदासः कर्तव्यः। क्रियते चेत् सर्वत्रापि प्रत्ययान्त भिन्नस्य अभावात् प्रातिपदिक संज्ञा न भवति। अतः दोषाः न वर्तन्ते इति श्रीमतां भट्टोजिदीक्षितानाम् आशयः। आचार्यः, हाँ, प्रत्ययान्त पर्युदासु पक्षे एते दोषाः न भवन्ति वा? किं किं? हरि ओम्, न श्रूयते सम्यक्। पर्युदास पक्षे प्रत्ययान्त पर्युदास पक्षे एते दोषाः न सन्ति वा? न सन्ति। प्रत्ययान्त पर्युदास पक्षे यतो प्रत्ययान्त पर्युदास पक्षे अर्थः कः भवति? प्रत्ययान्त भिन्नम् अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञं स्यात्। तर्हि हरिषु अयं शब्दः प्रत्ययान्तः वर्तते, प्रत्ययान्त भिन्नो वा? मयंक जी, प्रत्ययान्तः वर्तते। तर्हि प्रत्ययान्त भिन्नः नास्ति, अतः तस्य प्रातिपदिक संज्ञा प्रत्ययान्तः वर्तते। तर्हि प्रत्ययान्त भिन्नः अयं शब्दः नास्ति, तर्हि तस्य प्रातिपदिक संज्ञा न भविष्यति। नास्ति। अतः प्रत्ययान्त पर्युदास पक्षेपि अयं दोषः न वर्तते। अयं कदा दोषः? यदा प्रत्ययान्त पर्युदासोऽपि नास्ति, प्रत्ययान्त तदादि पर्युदासोऽपि नास्ति, तदा अयं दोषः। इदानीं पूर्वपक्षी कथयति यत् प्रत्ययान्त तदादि पर्युदासस्य प्रत्ययान्त तदादि पर्युदासा भावे भवद्भिः सिद्धान्तिभिः ये दोषाः प्रतिपादिताः ते दोषाः वस्तुतः नैव युक्ताः वर्तन्ते। कथम्?
अधुना प्रत्ययान्त तदादि पर्युदासाभावे प्रथमः दोषः भवद्भिः उत्पादितः हरिषु इत्यस्मात् शब्दात् एकवचनम् औत्सर्गिकं करिष्यते इति भाष्य प्रामाण्यात् एकवचन संज्ञक प्रत्ययस्य उत्सर्गतः उत्पत्ति स्यात् इति प्रथमः दोषः। पूर्वपक्षी कथयति यत् एकवचनम् उत्सर्गतः करिष्यते इति भाष्य सिद्धान्तः गमके सत्येव प्रवर्तते। यत्र औत्सर्गतः एकवचनोत्पत्ति स्वीकारे किंचित् गमकम् अस्ति तत्रैव उत्सर्गतः एकवचनं प्रवर्तते भाष्य प्रामाण्यात्। यथा पश्यन्तु, इदम् एकवचनम् उत्सर्गतः करिष्यते, इदं वचनं भाष्यकारैः कदा उक्तं? यदा सुऔजस् इति सूत्रे प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा, कर्मणि द्वितीया, कर्तृकरणयोस् तृतीया इत्यादि सूत्राणाम् एकवाक्यता भवति। अथ च द्वेकयोः द्विवचनैकवचने बहुषु बहुवचनम् इति सूत्रस्य एकवाक्यता। तदा यदि प्रथमा विभक्तिः उत्पाद्या चेत् अर्थः कः भवति? प्रातिपदिकार्थगत एकत्व विवक्षायाम् एकवचन संज्ञकः परत्व विशिष्टः प्रत्यय संज्ञकः सु भवति। एतादृशः अर्थः। द्वितीया विभक्तिः उत्पाद्या चेत् यदा पंचकं प्रातिपदिकार्थः तदा कर्म वाचकं यत् प्रातिपदिकम् तस्मात् द्वितीया संज्ञकः परत्व विशिष्टः प्रत्ययः भवति। एवं अर्थः। तथा एतादृश अर्थे स्वीकारे हुम फट इत्यादि शब्देभ्यः प्रथमा विभक्ति द्वितीया वा विभक्तिः न सिद्ध्यति। कथम? हुम फट एते अव्यय संज्ञकाः वर्तन्ते। तर्हि अव्यय इत्युक्ते सदृशं त्रिषु लुङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्न वेत्ति तदव्ययम्। तर्हि अव्यये लिंगम न भासते, संख्यायाः प्रतीतिः न भवति, एवंच कारकतयापि तस्य अन्वयः न भवति। तर्हि हुम फट शब्दात् सु विभक्तिः आनेतुं न शक्यते। कथं? कदा सुविभक्तिः आगच्छेत्? यदा प्रातिपदिकार्थगत एकत्व विवक्षायाम् एकवचन संज्ञकः परत्व विशिष्टः प्रत्यय संज्ञकः सुप्रत्ययो भवति। कदा? यदा हुम फट इत्यादि प्रातिपदिकस्य यः अर्थः तद्गतम् एकत्वं विवक्षितं स्यात् तदा। किन्तु हुम फट एते अव्यय शब्दाः वर्तन्ते, तत्र एकत्वादयः न भासन्ते। अतः हुम फट पदार्थगत एकत्वस्य विवक्षा कर्तुं न शक्यते। अतः हुम फट इत्यादि शब्देभ्यः, हुम फट इति उपलक्षणं, स्वस्ति, स्वाहा, स्वधा, वषट् इत्यादि शब्देभ्यः एकवचनस्य
प्रतीत्यभावात् कर्मादेश्च प्रतीत्यभावात् तेभ्यः सुपः उत्पत्तिः न संभवति। अतः भाष्यकारैः उक्तम् एकवचनम् औत्सर्गिकं करिष्यते। अत्र हुं फट् इत्यादि अव्ययेभ्यः एकवचन संज्ञक सुप् विभक्त्युत्पत्ति स्वीकारे प्रमाणं वर्तते। गमकम् अस्ति। किं गमकम्? अव्ययादाप्सुपः इति सूत्रं गमकं वर्तते। कथम्? अव्ययादाप्सुपः इति सूत्रेण अव्ययात् विहितस्य सुपः अव्ययात् विहितायाः आपश्च लुक् विधीयते। इदानीम् अव्ययेभ्यः कदापि सुबुत्पत्तिः न संभवति, यतोहि अव्ययेषु लिंगसंख्याकारकादीनां प्रतीतिः न भवति। अतः लिंगसंख्याकारकादीनाम् अप्रतीत्या तेभ्यः सुपः उत्पत्तिः न संभवति। एवंच अव्ययेभ्यः सुपः विहितत्वाभावात् अव्ययेभ्यः विहितस्य सुपः लुग्विधानार्थं कृतम् अव्ययादाप्सुपः इति सूत्रं व्यर्थं स्यात्। तदेव व्यर्थीभूय ज्ञापयति यत् अव्ययेभ्यः संख्या प्रतीत्यभावेपि एकवचन संज्ञकः सुप्रत्ययः भवति इत्यभिप्रायेण भाष्यकारैः एकवचनम् उत्सर्गतः करिष्यते इत्युक्तम्। तर्हि एकवचनम् उत्सर्गतः करिष्यते अनेन भाष्यवचनेन एकवचन संज्ञक प्रत्ययोत्पत्तिः सति गमके एव भवति। अत्र हरिषु अयं शब्दः न अव्यय शब्दः। अतः तेभ्यः औत्सर्गिकम् एकवचनं भवितुं नार्हति। अतः प्रातिपदिक संज्ञायाः सत्त्वे औत्सर्गिकम् एकवचनं स्यात् इति आपत्तिः दातुं न शक्यते इति प्रथमं दूषणं पूर्वपक्षिभिः निराकृतम्। द्वितीयः दोषः दत्तः आसीत् यत् हरिषु इत्यस्य यदि प्रत्ययान्त तदादेः प्रातिपदिक संज्ञा स्यात् तथा च सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुपः लुक् स्यात्। अधुना सापि आपत्तिः दातुं न शक्यते, यतोहि सुपो धातु प्रातिपदिकयोः अनेन सूत्रेण प्रातिपदिकावयवस्य सुपः धात्ववयवस्य सुपश्च लुक् विधीयते। तर्हि धात्ववयवस्य सुपः लुक् विधीयते। तर्हि कीदृशस्य धात्ववयवस्य सुपः लुक् विधीयते? तर्हि सुप्तिङ् इतर समभिव्याहृतस्य सुपः लुग् विधीयते। एवंच धात्ववयवस्य सुप्तिङ् इतर समभिव्याहृत सुपः लुग् विधीयते। तत्साहचर्यात् प्रातिपदिकावयवः सुप् अपि कीदृशः ग्राह्यः? सुप्तिङ् इतर समभिव्याहृतः सुप् एव ग्राह्यः। धात्ववयवः सुप्तिङ् इतर समभिव्याहृतः भवति। तत्साहचर्यात् प्रातिपदिकावयवः सुप् अपि सुप्
सुप्तिं इतर समभिव्याहृतेव अस्मिन् सूत्रे ग्रहिष्यते इति शब्दरत्नकारैः उक्तम्। धातु साहचर्यात् सुप्तिं इतर समभिव्याहृतस्य लुक् विधानाच्च अत्र न सुपः लुक् इति। अधुना स शब्दरत्न ग्रंथः किंचित व्याख्येयः वर्तते यत् सुप्तिं इतर समभिव्याहृतस्य सुपः लुक् इत्यस्य कः अभिप्रायः इत्यस्य यदि अभिप्रायः स्यात् यत् सुप्तिं इतर यह तत्समभिव्याहृतस्य सुपः लुक् तथा च हरिषु इत्यत्र सुपः लुगापत्तिः तदवस्था यतोहि सुप् वर्तते षु इति तदितर भवति हरि इति पुनः तत्समभिव्याहृत सुप् हरिशब्दात् विहितः सुप्रत्ययः तस्य लुगापत्तिः वर्तते एव। अतः स ग्रंथः किंचित व्याख्येयः वर्तते। तर्हि सुप्तिं समभिव्याहृतस्य सुपः इत्यस्मिन् शब्दरत्न ग्रंथे सुप्तिं पदं स्वविशिष्ट परं वर्तते। एवंच सुप्तिं इत्यस्य अर्थः सुप्तिं विशिष्ट तदनन्तरम् इतर समभिव्याहृतस्य सुपः इति अस्ति। इदानीं वाक्य योजना जाता सुप्तिं इत्यस्य अर्थः वर्तते सुप्तिं विशिष्ट। तर्हि सुप्तिं विशिष्ट इतर समभिव्याहृतस्य सुप् भविष्यत् सुपः लुग् भवति धातु साहचर्यात्। अधुना वैशिष्ट्यञ्च स्वेतरत्व स्वप्रकृति घटक इतरत्व इत्युभय संबंधेन। सुप्तिं वैशिष्ट्यञ्च स्वेतरत्व स्वप्रकृति घटक इतरत्व इत्युभय संबंधेन। यथा पश्यन्तु अधुना आत्मनः पुत्रम् इच्छति इति विग्रहे सुपः आत्मनः क्यच् इति सूत्रेण पुत्र अम् इत्यस्मात् शब्दात् क्यच् प्रत्ययः भवति। तर्हि अधुना क्यच् प्रत्ययस्य प्रकृतिः वर्तते पुत्र अम् इति। क्यजन्तस्य च सनाद्यन्ता धातवः इति सूत्रेण धातु संज्ञा भवति। तद अवयव सुप वर्तते अम् इति तस्य सुपो धातु प्रातिपदिकयोः इति सूत्रेण लुग् भवति। अधुना अयम् अम् प्रत्ययः कीदृशः वर्तते सुप्तिं विशिष्ट इतर समभिव्याहृत अम् वर्तते। यतोहि सुप्तिं वैशिष्ट्यञ्च स्वेतरत्व स्वप्रकृति घटक इतरत्व इत्युभय संबंधेन। तथा च स्वम् अत्र अम् तद इतरत्वं पुत्र शब्दे वर्तते। क्यचि अपि अस्ति उभयत्रापि वर्तते। अम् इतरत्वम् इतरत्वम् इत्यस्य अर्थः भिन्नत्वम्। तर्हि अम् भिन्नत्वं पुत्र शब्देपि अस्ति क्यच् प्रत्ययेपि अस्ति इति कृत्वा प्रथम संबंधः उभयत्रापि गच्छति। द्वितीयः संबंधः वर्तते स्वप्रकृति घटक इतरत्व। तर्हि स्वम् अम् तत् प्रकृति वर्तते पुत्र इति तद् घटक प उ त र अ तदितरत्वं पुत्र स्वप्रकृति घटक इतरत्वं
पुत्र शब्दे नास्ति इति कृत्वा पुत्र शब्दे द्वितीयः संबंधः नास्ति। क्यचित् वर्तते, यतोहि स्वम अम तत् प्रकृति पुत्र इति तद घटक प उ त र अ इमे वर्णाः तद इतरत्वं क्यच प्रत्यये वर्तते। अतः स्वेतरत्व स्वप्रकृति घटकेतरत्व इत्युभय संबंधेन अं विशिष्टः भवति क्यच इति। अतः स्वविशिष्ट भवति क्यच, स्वविशिष्टेतर भवति पुत्र इति। तत्समभिव्याहृतः सुप् वर्तते अं तस्य लुग् भवति इति एकत्र समन्वयः जातः। तत्साहचर्यात् प्रातिपदिकावयवः अपि सुप् कीदृशः गृह्यते? सुप्तिं विशिष्ट इतर समभिव्याहृत सुप् एव गृह्यते। अत्रापि सुप्तिं वैशिष्ट्यं च स्वेतरत्व स्वप्रकृति घटकेतरत्व इत्युभय संबंधेन। यथा प्रातिपदिकावयवत्वात् सुपः लुक् कुत्र भवति? राजन्ङस् पुरुषु। अत्र समासत्वात् प्रातिपदिक संज्ञा, तदनन्तरं प्रातिपदिकावयवत्वात् सुपः लुक् भवति। तर्हि अत्र प्रातिपदिकावयवः सुप् कीदृशः वर्तते? तर्हि सुप्तिं विशिष्ट इतर समभिव्याहृत सुप् अस्ति। सुप्तिं विशिष्ट, सुप्तिं वैशिष्ट्यं च स्वेतरत्व स्वप्रकृति घटकेतरत्व इत्युभय संबंधेन। तथा च स्वशब्देन यदि ङस् प्रत्ययः गृह्यते तर्हि स्वेतरत्व संबंधेन स्वविशिष्टः भवति पुरुष इति। यद्यपि राजन शब्दोपि भवति किंतु तत्र द्वितीयः संबंधः न गच्छति इति कृत्वा उभय संबंधेन ङस् इति सुविशिष्टः राजन शब्दः न भवति। तर्हि स्वं ङस् तदितरत्वं पुत्र शब्दे पुरुष शब्दे वर्तते। एवंच स्वेतरत्व स्वप्रकृति घटकेतरत्व स्वं ङस् प्रत्ययः तत्प्रकृति राजनिति तद घटक वर्णः र आ ज अ न तद इतरत्वं अपि पुरुष शब्दे वर्तते। अतः स्वेतरत्व स्वघटक प्रकृति स्वप्रकृति घटकेतरत्व इत्युभय संबंधेन ङस् विशिष्टः पुरुष इति। तद इतर वर्तते राजन इति। तत्समभिव्याहृत सुपस्ति ङस् तस्य लुग् भवति। एवमेव स्वशब्देन सु तद विशिष्टः भवति राजन्, यतोहि श्वेतरत्वमपि अस्ति। स्वप्रकृति पुरुष इति तद घटक प उ र उ ष अ इमे वर्णाः तदितरत्वमपि राजन शब्दे वर्तते। अतः सुविशिष्टः राजन शब्दः तद इतर भवति पुरुष शब्दः तत्समभिव्याहृत सुप्रत्ययः वर्तते तस्यापि लुग् भवति। एवंच हरिषु इत्यत्र स्वविशिष्टः इत्युक्ते सुविशिष्टः कश्चन अपि वर्णः न वर्तते। यदि स्वपदेन सप्तमी बहुवचन संज्ञकः सुप्रत्ययः गृह्यते तर्हि स्वेतरत्वं वर्तते हरिशब्दे, किंतु स्वप्रकृति घटकेतरत्व नास्ति। अतः एकसत्वेपि द्वयं नास्ति इति कृत्वा अत्र स्वप्रकृति सुविशिष्टः हरिशब्दः न जातः।
अतः यत्र एक एव शब्दः वर्तते, एकस्मादेव शब्दात् सुप्रत्ययः विहितः, तस्य प्रातिपदिक संज्ञायां सत्यामपि तदवयवस्य सुपः लुक् वक्तुं न शक्यते। एवञ्च हरिषु इत्यत्र सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुपः लुक् अपि वक्तुं न शक्यते इति सुबन्तस्थले प्रत्ययान्त तदादि पर्युदासाभावेपि दोषाः न वर्तन्ते। तिङन्तस्थले पश्यामः, तिङन्तस्थले पचेरन् इत्यत्र दोषः दत्तः आसीत्। पचेरन् इत्यस्य यदि प्रातिपदिक संज्ञा स्यात् तर्हि नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नलोपापत्तिः स्यात्। किन्तु अत्र नलोपापत्तिः दातुं न शक्यते, यतोहि यदि नलोपः स्यात् तर्हि झस्य रन् इति सूत्रे नकारोच्चारणं व्यर्थं स्यात्। यत्र यत्र झस्य स्थाने रन् अयन् आदेशः स्यात् तत्र सर्वत्रापि प्रातिपदिक संज्ञायां सत्यां नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोप एव स्यात्। तथा च झस्य रन् इत्यत्र नकारोच्चारणं व्यर्थं स्यात्। अतः नकारोच्चारण सामर्थ्यात् पचेरन् इत्यत्र सर्वस्मिन् इत्यत्र च नलोपापत्तिः दातुं न शक्यते। अतः प्रत्ययान्त तदादि पर्युदासये पर्युदासा अभावेपि न कश्चन दोषः। अतः अतिव्याप्तिबारकतया प्रत्ययान्त तदादि पर्युदासः न कर्तव्यः इति पूर्वपक्षिणाम् आशयः। तदुपरि सिद्धान्ती वदति सत्यं भवद्भिः यथा ज्ञापकम् आश्रित्य दोषाः वारिताः तद्रीत्या दोषाः नैव संभवन्ति, किन्तु अनेक ज्ञापकाश्रयणापेक्षया प्रत्ययान्त तदादि पर्युदासे एव लाघवं वर्तते। यतोहि यदा प्रत्ययान्त तदादि पर्युदासः क्रियते तदा सुपो धातु प्रातिपदिकयोः इत्यत्र धातु साहचर्यं न ग्राह्यं भवति। झस्य रन् इत्यत्र नकारोच्चारण सामर्थ्यात् नस्य न लोपः, पचेरन् इत्यत्र नस्य न लोपः, नसिंयोः स्मात् स्मिनौ इत्यत्र नकारोच्चारण सामर्थ्यात् सर्वस्मिन् इत्यत्र न लोपः। एतत् सर्वं न स्वीकर्तव्यं भवति। अतः अनेकविध ज्ञापकाश्रयणापेक्षया प्रत्ययान्त तदादि पर्युदासे एव लाघवं वर्तते। अतः लाघवात् प्रत्ययान्त तदादि पर्युदासः कृतः इति सिद्धान्तिभिः उच्यते। तदुपरि पूर्वपक्षिभिः उच्यते। अस्तु, अधुना प्रत्ययान्त तदादि पर्युदासे पर्युदासः भवद्भिः किमर्थम् अंगीकृतः? अतिव्याप्ति दोष वारणार्थं। किन्तु प्रत्ययान्त तदादि पर्युदासे कृतेपि काण्डे कुड्ये इत्यत्र प्रातिपदिक संज्ञायाः आपत्तिः तदवस्था, अर्थात प्रत्ययान्त तदादि पर्युदासे कृतेपि अतिव्याप्ति दोषस्य वारणं न भवति। कथं? काण्डे, काण्ड शब्दात् सप्तमी एकवचने ङि प्रत्यये अनुबंध लोपे काण्ड इ इति जाते आद्गुणः इति सूत्रेण गुणे कृते काण्डे, तद्वदेव कुड्ये इति रूपम्। अत्र काण्ड शब्दावयव अकारस्य एवञ्च इकारस्य स्थाने आद्गुणः इति सूत्रेण गुणः भवति। तथा च अयं गुणः एकादेशः वर्तते। तथा च एकं सूत्रं वर्तते अन्तादिवच्च इति सूत्रं। तस्य सूत्रस्य अर्थः एकादेशस्य यः पूर्वस्थानी यश्च परः स्थानी तद घटितः यः समुदायः तदवृत्ति ये धर्माः ते धर्माः कृतैकादेशेऽपि अतिदिश्यन्ते। अत्र एकादेशः गुणरूप एकादेशः, एकादेशस्य पूर्वस्थानी वर्तते
कांड शब्दावयव डकारोत्तरवर्ती अकारः तद घटितः समुदायः कांड इति तदवृत्ति धर्मः प्रातिपदिकत्व रूपो धर्मः स धर्मः एकादेश विशिष्टे एकादेशः गुणरूप एकादेशः तद विशिष्टः भवति कांडे इति तत्र अतिदिश्यते एवंच कांडे इत्यत्र पूर्वान्तवद्भावेन अन्तादिवच्च इति सूत्रेण प्रातिपदिकत्वम् अतिदेष्टुं शक्यते एवमेव कुड्ये इत्यत्रापि तथा च अत्र प्रातिपदिकत्वस्य अतिदेशात् हरस्व नपुंसके प्रातिपदिकस्य इति सूत्रेण हरस्वत्वापत्तिः स्यात्। अतः प्रत्ययान्त तदादि पर्युदासे क्रियमाणेपि अतिव्याप्ति दोषस्य वारणं न भवति। तत्र सिद्धान्तिभिः समाधानं दीयते यत् संज्ञा परिभाषा विषये द्वौ पक्षौ स्तः कार्यकाल पक्षः यथोद्देश पक्षश्च। तर्हि अत्र कार्यकाल पक्षम् अंगीकुर्मः। कार्यकाल पक्षे यदा कार्यं तदा संज्ञा। तर्हि यदा ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रस्य प्रवृत्तिः यदा चिकीर्षिता तदा प्रातिपदिक संज्ञा अपेक्षते। तर्हि ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रस्य प्रवृत्तिः कदा चिकीर्षिता वर्तते? एकादेशे क्रियमाणे काण्डे कुड्डे इति निष्पन्न रूपे निष्पन्ने सति ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रस्य प्रवृत्तिः चिकीर्षिता वर्तते। तदानीं प्रातिपदिक संज्ञा अपेक्षते, किन्तु प्रातिपदिक संज्ञा भवितुं न अर्हति। यतोहि यथा भवद्भिः पूर्वान्तवद्भावेन प्रातिपदिकत्वम् आनीतं तद्वत् अस्माभिः परादिवद्भावेन एकादेशे प्रत्ययत्वम् आनीयते। एकादेशस्य यः परस्थानी इकारः तद घटितः समुदायः व्यपदेशिवद्भावेन इकार एव तद्वृत्तिधर्मः प्रत्ययत्वं सधर्मः एकादेश विशिष्टे एकारेपि अतिदेष्टुं शक्यते। अतः परादिवद्भावेन एकारः प्रत्ययः एवंच हलन्त कांड शब्दः हलन्त कुड्ड शब्दः एकदेश विकृतम् अनन्यवत् इति सूत्रेण तस्य प्रकृतिः एवंच परादिवद्भावेन प्रत्ययत्वम् आश्रित्य एकदेश विकृतम् अनन्यवत् इति न्यायेन हलन्ते कांड कुड्ड शब्दे प्रकृतित्वञ्च आरोप्य कांडे इति समुदायः प्रत्ययान्त तदादि एव भवति। प्रत्ययान्त तदादि भिन्नः न वर्तते। अतः कार्यकाल पक्षे प्रत्ययान्त तदादि पर्युदासस्य सत्वेन अत्र प्रत्ययान्त तदादि पर्युदास इति निषेधादेव प्रातिपदिक संज्ञा न भविष्यति। अतः प्रत्ययान्त तदादि पर्युदासे कृतेपि अत्र न दोषः। तदुपरि पूर्वपक्षी वदति यत् कार्यकाल पक्षे भवद्भिः उक्तं प्रातिपदिक संज्ञा अपेक्षते, किन्तु प्रातिपदिक संज्ञा अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेणैव अपेक्षते इति तु न नियमः। अपितु अन्येनापि केनचित् शास्त्रेण यदि प्रातिपदिक संज्ञा लब्धुं शक्यते तर्हि तेन शास्त्रेण भवतु। तर्हि सिद्धान्ती पृच्छति अन्येन केन शास्त्रेण भो? तर्हि पूर्वपक्षी वदति अन्तादिवच्च इति शास्त्रे। यतोहि अन्तादिवच्च इति शास्त्रम् अतिदेश शास्त्रम्। कस्य अतिदेशः अत्र क्रियते? प्रातिपदिक संज्ञायाः अतिदेशः क्रियते।
अतः अन्तादिवच्च इति शास्त्रं प्रकृतस्थले प्रातिपदिक संज्ञायाः अतिदेशं करोति। अतः इदमपि संज्ञाशास्त्रमेव। तर्हि कार्यकालपक्षे हरस्वो नपुंसके प्रातिपदिकस्य इत्यस्मिन् सूत्रे अतिदेशशास्त्रस्य अन्तादिवच्च इति शास्त्रस्य एकवाक्यता स्यात्। यदा एकवाक्यता भवति तदा पूर्वान्तवद्भावेन एकादेश विशिष्टे काण्डे इत्यत्र प्रातिपदिकत्वम् आनेतुं शक्यते एव। अत्र पूर्वान्तवद्भावेन एकारे प्रत्ययत्वम् एकदेश विकृतम् अनन्यवत् इति शास्त्रेण हलन्ते प्रकृतित्वम् आनीयताम्। तेन कः लाभः? न कश्चन लाभः भवति। यतोहि अस्माभिः अत्र प्रातिपदिक संज्ञा संपादनार्थम् अर्थवद धातुर प्रत्ययः प्रातिपदिकमिति सूत्रस्य प्रवृत्तिः न क्रियते, अपितु अन्तादिवच्च इति सूत्रस्य प्रवृत्तिः क्रियते। एवञ्च प्रकृतस्थले अन्तादिवच्च इति शास्त्रेण प्रातिपदिक संज्ञायाः विधानात् अन्तादिवच्च इति शास्त्रमपि संज्ञा विधायकमेव। अतः अन्तादिवच्च इति शास्त्र विषयेपि कार्यकाल पक्षः अस्त्येव। तर्हि कार्यकाल पक्षे यथा अर्थवत् सूत्रस्य हरस्व नपुंसके प्रातिपदिकमिति सूत्रेण एकवाक्यता, तदवत् अतिदेश विधायकस्य शास्त्रस्य अन्तादिवच्च इत्यस्य एकवाक्यता न भवति इत्यत्र किंचित् प्रमाणं न वर्तते। अपितु सर्वस्यापि संज्ञा विधायक शास्त्रस्य कार्यकाल पक्षे विधिशास्त्रेण सह एकवाक्यता भवत्येव। अतः अन्तादिवच्च इति शास्त्रस्य एकवाक्यता यदा कार्यकाल पक्षे हरस्व नपुंसके प्रातिपदिकस्य इति शास्त्रेण सह भवति, तदा पूर्वान्तवद्भावेन एकादेश विशिष्टे कार्यकाल पक्षेपि प्रातिपदिकत्वं स्यादेव। अतः दोषः हरस्व नपुंसके प्रातिपदिकस्य इति सूत्रेण हरस्वत्वापत्ति रूपः दोषः तदवस्थ एव। तदुपरि सिद्धांती वदति यत् सत्यम् इति एकः दोषः। पूर्वपक्षी वदति कार्यकाल पक्षे एकः दोषः, यथोद्देश पक्षे तु भवद्भिः सिद्धान्तिभिरपि दोषः अंगीकृतः एव। अतः कार्यकाल पक्षेपि दोषः अस्ति, यथोद्देश पक्षेपि दोषः वर्तते। तर्हि सिद्धान्ती इदानीम् उभय पक्ष साधारणम् इत्युक्ते कार्यकाल पक्षे यथोद्देश पक्षे च यथा दोषः न स्यात् तथा उभय पक्ष साधारणं समाधानं वदति। यत् सप्तम्यधिकरणे इति सूत्र घटक अधिकरणे इति निर्देशात् विभक्त्येकादेशो नान्तवत् इति ज्ञाप्यते। सप्तम्यधिकरणे इति सूत्र घटक अधिकरणे इति निर्देशात् विभक्त्येकादेशो नान्तवत्, अर्थात यत्र विभक्त्या सह एकादेशः जातः तत्र अन्तादिवच्च इति सूत्रं न प्रवर्तते। अतएव अधिकरणे इति निर्देशस्य संगतिः। अन्यथा यथा काण्डे कुड्डे इत्यत्र हरस्व नपुंसके प्रातिपदिकस्य इति सूत्रेण हरस्वत्वं स्यात् इति आपादनं पूर्वपक्षिभिः कृतं, तद्वत् अधिकरणे इत्यत्रापि अधिकरण शब्दात् सप्तमी एकवचन संज्ञकः निप्रत्ययः गुणे कृते अधिकरणे इति रूपम्। अत्रापि पूर्वान्तवद्भावेन अधिकरण शब्द वृत्ति प्रातिपदिकत्वम् एकादेश विशिष्टे अधिकरणे स्यात्। तथा च अत्रापि हरस्व नपुंसके प्रातिपदिकस्य इति सूत्रेण हरस्वत्वापत्तिः। तथा च एकारान्त अधिकरणे इति निर्देशानुपपत्तिः स्यात्, निर्देशस्य असंगतिः स्यात्। अतः सप्तम्यधिकरणे इति निर्देशात् विभक्ति एकादेशो नान्तवत्
इति ज्ञाप्यते। तथा च काण्डे कुड्डे इत्यत्रापि विभक्त्या सह एव एकादेशः जातः इति कृत्वा अत्रापि अन्तादिवच्च इति शास्त्रस्य प्रवृत्तिः न भविष्यति। अतः पूर्वान्तवद्भावेन एकादेश विशिष्टे प्रातिपदिकत्वम् अतिदेष्टुं न शक्यते। अतः अत्र न दोषः। तदुपरि पूर्वपक्षी वदति यत् अस्तु अधुना काण्डे कुड्डे इत्यत्र हरस्वत्वापत्ति रूप एव दोषः आसीत् इति तु न, अत्र स्वादुत्पत्तिः अपि वक्तुं शक्यते। तर्हि अधिकरणे इति निर्देशात्, सप्तम्यधिकरणे इति सूत्र घटक अधिकरणे इति निर्देशात् अस्माभिः विशेषापेक्षमपि ज्ञापनं कर्तुं शक्यते। विशेषापेक्षं ज्ञापकं किं तर्हि हरस्वे कर्तव्ये विभक्त्येकादेशो नान्तवत्, हरस्वत्वे कर्तव्ये विभक्त्येकादेशो नान्तवत्। एवंच अधुना अधिकरणे इति निर्देशस्य संगतिः भवति। यतोहि अत्र यदि अन्तादिवच्च सूत्रस्य प्रवृत्तिः स्यात् तर्हि हरस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण हरस्वत्वापत्तिः स्यात्। अतः अधिकरणे इति निर्देशात् हरस्वे कर्तव्ये विभक्ति एकादेशो नान्तवत् इति विशेषापेक्षं ज्ञापकम् अस्ति। तथा च काण्डे कुड्डे इत्यत्र हरस्व अनेन ज्ञापनेन हरस्वत्वापत्तिः वारयितुं शक्यते, किन्तु सुप्रत्ययस्य उत्पत्तिस्तु वारयितुं न शक्यते। अतः सुप्रत्ययस्य उत्पत्ति रूपः दोषः तदवस्थः। तदुपरि सिद्धान्ती वदति यत् अस्तु विभक्त्येकादेशो नान्तवत् इति सामान्यापेक्ष ज्ञापनं सप्तम्यधिकरणे इति सूत्र घटक अधिकरणे इति निर्देशेन अस्माभिः न क्रियते, अपितु हरस्वो नपुंसके प्रातिपदिकस्य इति सूत्र घटक प्रातिपदिक ग्रहणेन विभक्त्येकादेशो नान्तवत् इति सामान्यापेक्षं ज्ञापनं क्रियते। कः अभिप्रायः? तर्हि सिद्धान्ती वदति यत् पंचकं प्रातिपदिकार्थः वर्तते। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रातिरिक्तं सर्वत्रापि पंचकं प्रातिपदिकार्थः पंचकं प्रातिपदिकार्थः इति मतं स्वीकृतं वर्तते। तर्हि स्वार्थ द्रव्य लिंग संख्या कारकम इति पंचकं प्रातिपदिकार्थः। तर्हि नपुंसकत्वमपि प्रातिपदिकस्यैव अर्थः। तर्हि हरस्वो नपुंसके इत्यत्र सप्तमी वर्तते। तर्हि नपुंसके नपुंसक इत्यधिकरणम् अस्ति। कस्य? प्रातिपदिकस्य। केन संबंधेन? वाच्यवाचक भाव संबंधेन प्रातिपदिकस्य अधिकरणं वर्तते नपुंसक इति। वाच्यवाचक भाव संबंधेन शब्दस्याधिकरणम् अर्थः भवति। तथा च अधुना हरस्वो नपुंसके एतावदेव सूत्रमस्तु, प्रातिपदिकस्य इति मास्तु। अधुना नपुंसके वाच्यवाचक भाव संबंधेन विद्यमानस्य, तर्हि नपुंसके अर्थे वाच्यवाचक भाव संबंधेन विद्यमानं प्रातिपदिकमेव भविष्यति। यतोहि यस्य शब्दस्य यः अर्थः तस्मिन् अर्थे वाच्यवाचक भाव संबंधेन स शब्द एव तिष्ठति। तर्हि नपुंसकत्वं प्रातिपदिकस्यैव अर्थः, न अन्यस्य कस्यचित्।
तर्हि वाच्यवाचक भाव संबंधेन नपुंसके अर्थे विद्यमानं प्रातिपदिकमेव भविष्यति। तथा च नपुंसके विद्यमानस्य अन्त्यस्य अचः हरस्वं स्यात्। एतावत्युच्यमानेऽपि प्रातिपदिकस्य लाभः भविष्यत्येव। तर्हि प्रातिपदिक ग्रहणं किमर्थम्? तर्हि प्रातिपदिक ग्रहणं विभक्त्येकादेशो नान्तवत् इति ज्ञापनार्थं वर्तते। अतः विभक्त्येकादेशो नान्तवत् इति ज्ञापनेन कांडे कुड्डे इत्यत्र ये अन्तादिवच्च इति सूत्रस्य प्रवृत्तिं कृत्वा प्रातिपदिकत्वम् आनेतुं न शक्यते। अतः सुप्रत्ययस्य उत्पत्तिरूपः दोषः नास्ति। तदुपरि पूर्वपक्षी वदति यत् भाष्ये तु प्रातिपदिक ग्रहणं सत्व प्रधानार्थ लाभार्थं वर्तते इत्येकम्। अधुना स विषयः अन्यः। अधुना प्रकृतस्थले हरस्व नपुंसके प्रातिपदिकस्य इति सूत्रे प्रातिपदिक ग्रहणेन विभक्त्येकादेशो नान्तवत् इति वचनं ज्ञापितम्। एवंच विभक्त्येका उत्तम जी, हाँ गुरुजी। हाँ सावधानतया शृण्वन्तु। हाँ सैकत जी, सैकत महोदयः नास्ति? सैकत जी अस्तु। तर्हि विभक्त्येकादेशो नान्तवत् इति वचनस्य ज्ञापकं किं वर्तते? हरस्व नपुंसके प्रातिपदिकस्य इति सूत्रे प्रातिपदिक ग्रहणम् इति सिद्धान्तिना उक्तम्। तदुपरि पूर्वपक्षी वदति यत् ज्ञापकं तदेव वरम् यत् स्वांसे चरितार्थं वचन सिद्धि फलमन्यत्। तर्हि अत्र प्रकृतस्थले वचनं वर्तते विभक्त्येकादेशो नान्तवत्, ज्ञापकमस्ति हरस्व नपुंसके प्रातिपदिकस्य इति सूत्रे प्रातिपदिक ग्रहणं, फलं वर्तते कांडे कुड्डे इत्यत्र पूर्वान्तवद्भावेन प्रातिपदिकत्वं न भवति इति तस्य फलमस्ति। तर्हि यत्र किंचित ज्ञाप्यते तत्र त्रयेण भाव्यम्। ज्ञाप्यं, ज्ञापकं, स्वांसे चारितार्थ्यञ्च। तर्हि अत्र ज्ञाप्यम् अस्ति विभक्त्येकादेशो नान्तवत्, ज्ञापकं वर्तते हरस्व नपुंसके प्रातिपदिकस्य इति सूत्रे प्रातिपदिक ग्रहणं, किंतु तस्य स्वांसे चारितार्थ्यं नास्ति। स्वांसे चारितार्थ्यम् इत्यस्य कः अर्थः भवति? ज्ञाप्यम् अस्तु, ज्ञापकं मास्तु। न्यायशास्त्रे स्वांसे चारितार्थ्यम् इत्यस्य व्यभिचार शंका अयम् अर्थः। तर्हि व्यभिचार शंकायाः निरासः अनुकूल तर्केण भवति। यथा पर्वतो वह्निमान् धूमात्, अत्र ज्ञापकं वर्तते धूमः, ज्ञाप्यः वर्तते वह्निः। तर्हि
ज्ञाप्यः अस्तु ज्ञापकः मास्तु इति व्यभिचार शंका यदा क्रियते अथवा ज्ञापकम अस्तु ज्ञाप्यम मास्तु, ज्ञापकम अस्तु ज्ञापकम मास्तु इति इत्यस्य कः अर्थः? धूमः अस्तु वह्निः मास्तु। यदि यदि एतादृशी व्यभिचार शंका क्रियते तदानीम् अनुकूलतर्कः उपस्थाप्यते। यदि धूमः वह्निव्यभिचारी स्यात् तर्हि वह्निजन्यो न स्यात्। तर्हि अनुकूलतर्केन व्यभिचारशंकायाः निरासः भवति। अत्र व्याकरणशास्त्रे किञ्चित् विपरीतं। ज्ञाप्यम् अस्तु ज्ञापकं मास्तु, ज्ञाप्यम् अस्तु ज्ञापकं मास्तु इति यदि शंका क्रियेत तस्याः शंकायाः निवारणार्थं यदा कश्चन उपायः अस्ति अथवा एतादृशी शंकायां जातायां दोषः भवति तदा तस्य स्वांसे चारितार्थ्यं वक्तुं शक्यते। यथा अनेकाल्सित् सर्वस्य इति सूत्रघटकशित् ग्रहणेन नानुबन्धकृतम् अनेकाल्त्वम् इयं परिभाषा ज्ञापिता। अधुना अत्र ज्ञाप्यमस्तु ज्ञापकं मास्तु एतादृशी शंका क्रियते। तथा च औष् शी इमे आदेशाः सर्वादेशाः न स्युः औष् इत्यस्य अनेकाल्त्वाभावात् शी इत्यस्य अनेकाल्त्वाभावात्। अतः सर्वादेश संपाद औषादीनां सर्वादेश संपादनार्थं षित् ग्रहणस्य स्वांसे चारितार्थ्यम् अस्ति। अत्रापि ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रेपि प्रातिपदिक ग्रहणेन विभक्ति एकादेशो नान्तवत् इति वचनं ज्ञाप्यं भवति चेत् अधुना ज्ञाप्यमस्तु ज्ञापकं मास्तु केवलं विभक्ति एकादेशो नान्तवत्। तथा सति अत्र अधिकरणे इति निर्देशस्यापि उपपत्तिः काण्डे कुड्डे इत्यत्र प्रातिपदिकत्वभावः अपि सिद्धो भवति। तर्हि अधुना प्रातिपदिक ग्रहणस्य स्वांसे चारितार्थ्यं नास्ति, प्रातिपदिक ग्रहणं मास्तु। ह्रस्व नपुंसके नपुंसके वाच्यवाचक भाव संबंधेन विद्यमानस्य ह्रस्वं भवति। एतादृशार्थ स्वीकारेपि प्रातिपदिक इत्यस्य लाभः भविष्यत्येव, प्रातिपदिक ग्रहणस्य स्वांसे चारितार्थ्यं न वर्तते। अतः स्वांसे चारितार्थ्याभावात् प्रातिपदिक ग्रहणेन विभक्ति एकादेशो नान्तवत् इति सामान्यापेक्षं ज्ञापनं कर्तुं न शक्यते। तर्हि हरिषु करोषि इत्यादौ हरस्वत्वापत्तेः वारणे कृतेपि स्वाद्युत्पत्तिः तदवस्था इति पूर्वपक्षिभिः उच्यते। तदुपरि सिद्धान्तिभिः उच्यते यत् भवद्भिरेव प्रत्ययान्त तदादि पर्युदासस्य प्रयोजन खंडनावसरे सति गमके एव एकवचनम् उत्सर्गतः करिष्यते इति स्वीकृतमासीत्। यत्र किंचित् गमकम् अस्ति तत्रैव एकवचनम् उत्सर्गतः भवति। हरिषु इत्यत्र तु एकवचनोत्पत्ति स्वीकारे किंचित् गमकं न वर्तते। हुम फट् इत्यादि शब्देभ्यः एकवचनोत्पत्ति स्वीकारे अव्ययादाप् सुपः इति सूत्रं गमकम् अस्ति। अतः सति गमके एव एकवचनं भविष्यति इति भवद्भिरेव निरूपितमासीत्, स्वीकृतं च आसीत्। तत् अस्माकमपि अभीष्टं वर्तते। तर्हि अत्र काण्डे कुड्डे इत्यत्रापि काण्डे कुड्डे इत्यादि शब्देभ्यः एकवचन
उत्पत्ति स्वीकारे किंचित गमकम नास्ति, अतः गमकाभावादेव एकवचन संज्ञक प्रत्ययोत्पत्ति भवितुं नार्हति। अतः प्रातिपदिक ग्रहणस्य ज्ञापकत्वाभावेपि कांडे कुड्डे इत्यत्र हरस्वत्वापत्तिः स्वादुत्पत्तिर्वा भवद्भिः दातुं न शक्यते। अतः प्रत्ययान्त तदादि पर्युदासस्य अव्याप्ति दोष वारकतया अतिव्याप्ति दोष वारकतया च प्रयोजनम् अस्ति। अतः प्रत्ययान्त तदादि पर्युदासः सार्थकः। एतावता प्रत्ययान्त तदादि पर्युदास विषये ये विचाराः आसन् ते विचाराः यथामति यथाकालं भवतां सर्वेषां पुरतः निवेदिताः। इतः परं धातु पर्युदासः, अर्थवत्वं, प्रत्यय पर्युदासः इति त्रयः विषयाः अवशिष्टाः वर्तन्ते। यद्यपि प्रत्ययान्त तदादि पर्युदास विषये अन्येपि विचाराः वर्तन्ते, किन्तु आचार्यैः अत्र वर्तमानैः विद्वद्भिः न्याय शैल्या प्रयोगः तथा मास्तु इति कृत्वा प्रत्ययान्त तदादि विषये एतावन्त एव विचाराः वर्तन्ते। तानेव उक्त्वा अद्य यदि जिज्ञासूनां जिज्ञासा वर्तते तर्हि ते जिज्ञासवः प्रार्थ्यन्ते यत् स्वकीयां जिज्ञासां कुर्वन्तु इति। हरि ओम। न श्रूयते? आं श्रूयते महोदय। श्रूयते महोदय। तर्हि काचित् जिज्ञासा अस्ति? महोदय, स्वप्रकृति घटके तरत्वं आचार्य। हरिषु इत्यत्र अवसानं स्वीकर्तुं शक्यते वा? किं किं? हरिषु इत्यत्र अवसानम् अभावः, तर्हि अभावं स्वीकुर्मः स्वप्रकृति घटके तरत्वम् इत्यनेन, तर्हि न तदितरत्वं अधुना अभावे अभावः भेदः वक्तुं न शक्यते। अभावे घटाभावः पटाभाववत् इति न। अधुना अवसानं वर्णानाम् अभावः, उच्चारणाभावः, तर्हि स्वप्रकृति घटक इतरत्व स्वेतरत्व इत्युच्यमाने किं? स्वप्रतियोगिक भेदवत्व, स्वप्रकृति घटक प्रतियोगिक भेदवत्व अवसाने वक्तुं न शक्यते। यतोहि अग्रे किमस्ति? स्वविशिष्ट इतर समभिव्याहृत सुपः लुक्। तर्हि स्वविशिष्ट शब्देन यदि अवसानं गृह्यते तर्हि पुनः अवसान प्रतियोगिक भेदः। तर्हि अवसानम् इत्युक्ते वर्णानाम् उच्चारणाभावः, तत् प्रतियोगिक भेदः पुनः हरिषु इत्यत्र हरि शब्दे वक्तव्यः। तत् समभिव्याहृत सुपः लुक् एवञ्च तथा न वक्तुं शक्यते, यतोहि अत्र भेद भेदानियोगितया भाव पदार्थ एव विवक्षितः, अभाव पदार्थः न। यतोहि समनीयता भावयोः ऐक्यं भवति। यः अभावः समनीयतः तयोः अभावयोः ऐक्यं भवति। यः अभावः समनीयतः तयोः अभावयोः ऐक्यं भवति। पश्यन्तु, वायौ रूपाभावः अस्ति न वा? अस्ति। एवञ्च पृथ्वीत्वाभावः अस्ति न वा? अस्ति। अस्ति। तर्हि
रूपाभाव समनीयतः पृथ्वीत्वाभावः। रूपाभाव समनीयतः पृथ्वीत्वाभावः तयोः अभावयोः समानाधिकरण्य संबंधेन। अतः समनीयताभाव समनीयत शब्दस्य अर्थः भवति यत्र यत्र रूपाभावः, वायौ रूपाभावः अस्ति आम्। तत्र तत्र पृथ्वीत्वाभावः। पृथिव्यां रूपाभावः इति वक्तुं न शक्यते, यतोहि पृथिव्यां तु रूपः अस्त्येव। अवगतम्? आम् महोदय। तर्हि एवं भावपदार्थमेव स्वीकुर्मः, अभावपदार्थं एवम् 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 एवम्। आचार्यः इत्युक्ते भावपदार्थे एव कश्चन अभावः भवति। न भावपदार्थे अभावः न, अधुना भेदः अनियोगिकः एव विवक्षितः। भेदः भावपदार्थानियोगिकः एव विवक्षितः, यतोहि स्वविशिष्ट इतर समभिव्याहृत सुपः लुक् भवति। स्वविशिष्ट पदेन यदि भेदः अभावः अवसानं तदितरः पुनः वक्तव्यः, तर्हि अभाव भेद अभाव प्रतियोगिक भेदवान् कश्चन स्यात्। तर्हि अधुना अभावस्य भेदः वक्तव्यः। यदा भावः उच्यते चेत् भावानियोगिक भेदः भवति। अभावानुयोगिकः भेदः भवति वा कुत्रचित्? अभावानियोगिकः भेदः वक्तुं शक्यते। घटाभावः पटभिन्नः इति वक्तुं शक्यते। घटाभावः पटभिन्नः। घटाभावः अत्यन्ताभावः वर्तते, तत्र पटभेदः अस्ति। अतः अभावानियोगिकः अपि भेदः भवति न भवति इति न ब्रूमः, किन्तु अत्र संबंधे स्वेतरत्व स्वप्रकृति घटकेतरत्व। तर्हि स्वेतरत्व इत्यस्य अर्थः भवति स्वप्रतियोगिक भेदवान्। तर्हि स्वप्रतियोगिक भेदः यत्र उच्यते स भाव एव स्यात्, यतोहि पुनः तस्य भेदः ग्राह्यः वर्तते। पुनः तस्य भेदः अधुना स्वविशिष्ट, अत्र वैशिष्ट्य नियामकतया एव द्वौ संबन्धौ प्रविष्टौ, तत्र भेदयोः प्रवेशः वर्तते। पुनः अग्रे इतर पदम् अस्ति, पश्यन्तु। स्वविशिष्ट इतर समभिव्याहृत सुप्। तर्हि स्वं स्ववैशिष्ट्यं च स्वेतरत्व स्वप्रकृति घटक इतरत्व। तर्हि अत्र स्वविशिष्टतया एव भेदौ प्रविष्टौ स्तः। पुनः यदि अत्र अभावः गृह्यते स्वविशिष्ट स्वेतरत्व संबंधेन एवं च स्वप्रकृति घटकेतरत्व संबंधेन उच्चारणाभावः, तर्हि तत्प्रतियोगिक भेदः पुनः वक्तव्यः। आम् आम् महोदय। अवगतम्? हरि ओम्। अवगतम् अवगतम् महोदय। अवगतम् आचार्य। मम एकः प्रश्नः अस्ति। विभक्ति एकदेशः नान्तवत् इत्यस्य ज्ञापकं किमुक्तं पूर्वं यद् सप्तम्यधिकरणे इति सूत्रे अधिकरणे इति पदं तद् ज्ञापकं, तदनन्तरं पुनः उक्तं ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रे प्रातिपदिकस्य इति पदं तद् ज्ञापकं। यत् पूर्वं ज्ञापितम् आसीत् तत्र कः दोषः येन तत्र विशेषापेक्षमपि ज्ञापनं कर्तुं शक्यते स्म।
सप्तम्यधिकरणे इति निर्देशेन हरस्वे कर्तव्ये विभक्ति एकादेशो नान्तवत् एवञ्च हरस्व कर्तव्यतायाम् अन्तादिवच्च इति सूत्रस्य प्रवृत्तिः न स्यात्, किन्तु अधुना स्वादुत्पत्त्यर्थं तु अन्तादिवच्च इति सूत्रस्य आमामाम्। प्रवृत्तिः स्यादेव। अवगतम् अवगतम् अहम् अवगतम्? आम् आम् सत्यम्। अस्तु, अत्र स्थापयामः। आदिशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। पूज्यानां गुरुचरणानां चरणारविन्दयोः वाक्पुष्पाञ्जलिं समर्प्य अत्रैव विरमामि। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते